नमस्कार, मम नाम रक्षिता अस्ति। अहम वायुसेना विद्यालयस्य अष्टम अ कक्षायां पठामि। अहम अधुना केचन श्लोकान् श्रावयामि। आशा अस्ति यद् भवन्तः ध्यानेन श्रुष्यन्ति। प्रथम श्लोकः। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानं धर्मस्य तदात्मानं सृजामह्यम्। द्वितीय श्लोक। नाभिषेको न संस्कारः सिंहस्य क्रियते मृगः, विक्रमाजित राजस्य स्वयमेव मृगेन्द्रता। तृतीय श्लोक। मूर्खस्य पञ्चेन्हानि गर्वो दुर्वचनं तथा, क्रोधश्च दृढवादश्च परवाक्येषु वनादरः। चतुर्थी श्लोक। विद्वत्त्वं च नृपत्वं च नैव तुल्ये कदाचन, स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते। पंच श्लोक। पुस्तकस्थातु या विद्या परहस्तगतं च धनं, कार्यकाले समुत्पन्ने न सा विद्या न तद्धनं। धन्यवाद।